चरकसंहिता सूत्रस्थानं तृतीयोऽध्यायः। आरग्वधीयोऽध्यायः। अथात आरग्वधीयमध्यायं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। आरग्वध सैडगज करैंजो वासाकुडूची मदनं हरिद्रे श्र्याव्ः सुराव्ः खदिरो धवश्च निम्बो विडङ्गं करवीरकत्वक् ग्रन्थिश्च भौर्जो लशुनः शिरीषः स लोमशो गुग्गुलकृष्णगन्धे फणिज्झको वत्सकसप्तपर्णौ पीलूनिकुष्ठं सुमनः प्रवालाः वचाहरेणुस्त्रिवृता निकुम्भो भल्लातकं गैरिकमैजनैच मनःशिलाले गृहधूम एला काशीसलोध्रार्जुनमुस्तसर्जाः इत्यर्धरूपैर्विहिताः षडेते गोपित्तपीताः पुनरेव पिष्टाः सिद्धाः परं सर्षपतैलयुक्ताश्चूर्णप्रदेहाभिषजा प्रयोज्याः कुष्ठानि कृच्छ्राणि नवङ्किलासं सुरेशलुप्तं किटिभं सदद्रु भगन्धरार्ष्यान् सपचीं सपामां हन्युः प्रयुक्तास्त्वचिरान्नराणाम् कुष्ठं हरिद्रे सुरसं पटोलं निम्बाश्वगन्धे सुरदारुशिग्रू ससर्षपं तुम्बुरुधान्यवन्यं चण्डानि च चूर्णानि समानि कुर्यात् तैस्तक्रपिष्टैः प्रथमं शरीरं तैलाक्तमुद्वर्तयितुं यतेत तेनास्य कण्डूः पिडकाः सकोठाः कुष्ठानि शोफाश्च शमं व्रजन्ति कुष्ठामृतासङ्गकटङ्कटेरी कासीसकम्पिल्लकमुस्तलोध्राः सौगन्धिकं सर्जरसो विडङ्गं मनःशिलाले करवीरकत्वक् तैलाक्तगात्रस्य कृतानि चूर्णान्येतानि दद्यादवचूर्णनार्थं दद्रूः सकण्डूः किटिभानि पामा विचर्चिका चैव तथैति शान्तिम् मनःशिलाले मरिचानि तैलम् आर्कम्पयः कुष्ठहरः प्रदेहः तुत्थं विडङ्गं मरिचानि कुष्ठं लोध्रै च तद्वत् समनःशिलं स्यात् रसाञ्जनं स प्रपुन्नाडबीजं युक्तं कपित्थस्य रसेन लेपः करैञ्जबीजैडगजं सकुष्ठं गोमूत्रपिष्टै च परः प्रदेहः उभे हरिद्रे कुटजस्य बीजं करैञ्जबीजं सुमनः प्रवालान् त्वचं समध्यां हयमारकस्य लेपं तिलक्षारयुतं विदध्यात् मनःशिलात्वक् कुटजात् सकुष्ठात् सलोमशः सैडगजः करैजः ग्रन्थिश्च भौर्जः करवीरमूलं चूर्णानि साध्यानि तुषोदकेन पलाशनिर्दाहरसेन चापि कर्षोद्धृतान्याढकसंमितेन दर्वीप्रलेपं प्रवदन्ति लेपम् एतं परं कुष्ठनिसूदनाय पर्णानि पिष्ट्वा चतुरङ्गुलस्य तक्रेण पर्णान्यथ काकमाच्याः तैलाक्तगात्रस्य नरस्य कुष्ठान्युद्वर्तयेदश्वहनच्छदैश्च कोलङ्कुलत्थाः सुरदारुरास्नामाशातसी तैलफलानि कुष्ठं वचाशताह्वा यवचूर्णमम्लम् उष्णानि वातामयिनां प्रदेहः आनूपमत्स्यामिषवेसवारैरुष्णैः प्रदेहः पवनापहः स्यात् स्नेहैश्चतुर्भिर्दशमूलमिश्रैर्गन्धौषधैश्चानिलः प्रदेहः तक्रेण युक्तं यवचूर्णमुष्णं सक्षारमर्तिं जठरे निहन्यात् कुष्ठं शताह्वां सवचां यवानां चूर्णं सतैलाम्लमुशन्ति वाते उभे शताह्वे मधुकं मधूकं बलां प्रियालै च कशेरुकै च घृतं विदारी च सितोपलाय च कुर्यात् प्रदेहं पवने सरक्ते रास्नागुडूची मधुकं बले द्वे सजीवकं सर्षभकं पयश्च
घृतं च सिद्धं मधुशेषयुक्तं रक्तानिलार्तिं प्रणुदेत् प्रदेहः। वाते सरक्ते सघृतं प्रदेहो गोधूमचूर्णं छगलीपयश्च। नतोत्पलं चन्दनकुष्ठयुक्तं शिरोरुजायां सघृतं प्रदेहः। प्रपौण्डरीकं सुरदारुकुष्ठं यष्ट्याह्वमेला कमलोत्पले च। शिरोरुजायां सघृतः प्रदेहो लोहैरकापद्मकचोरकैश्च। रास्ना हरिद्रे नलदं शताह्वे द्वे देवदारूणि सितोपला च। जीवन्ति मूलं सघृतं सतैलम् आलेपनं पार्श्वरुजासु कोष्णम्। शैवालपद्मोत्पलवेत्रतुङ्गप्रपौण्डरीकाण्यमृणाललोद्रम्। प्रियङ्गुकालेयकचन्दनानि निर्वापणः स्यात् सघृतः प्रदेहः। सितालता वेतसपद्मकानि यष्ट्याह्वमैन्द्री नलिनानि दूर्वा। यवासमूलं कुशकाशयोश्च निर्वापणः स्याज्जलमेरका च। शैलेयमेला गुरुणी सकुष्ठे चण्डानतन्त्वक् सुरदारुरास्ना। शीतं निहन्यादचिरात् प्रदेहो विषं शिरीषस्तु स सिन्धुवारः। शिरीषलामज्जकहेमलोध्रैस्त्वग्दोषसंस्वेदहरः प्रघर्षः। पत्राम्बुलोध्राभयचन्दनानि शरीरदौर्गन्ध्यहरः प्रदेहः। तत्र श्लोकः। इहात्रिजः सिद्धतमानुवाच 32 सिद्धमहर्षिपूज्यः। चूर्णप्रदेहान् विविधामयघ्नान् आरग्वधीये जगतो हितार्थम्। इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने आरग्वधीयो नाम तृतीयोऽध्यायः।